कामाक्षि देव्यम्ब तवाग्रदृष्ट्या मूकस्वयं मूककविर्यथासीत् तथा कुरु त्वं परमेश जाये त्वत्पादमूले प्रणतं दयात्रे उत्तिष्ठोत्तिष्ठ वरदे उत्तिष्ठ जगदीश्वरी उत्तिष्ठ जगदाधारे त्रैलोक्यं मङ्गलं कुरु शृणोति कच्चिध्वनिरुद्धितोऽयं मृदङ्गभेरी पटहानकानां वेदध्वनिं शिक्षितभूपुराणां शृणोषि भद्रे कुरु सुप्रभातम् शृणोषि भद्रेणनु शङ्खघोषम् वैताళिकानां मधुरं च गानम् शृणोषि मातर्पितकुक्कुटानां ध्वनिं प्रभाते कुरु सुप्रभातम् मातर्निरीक्ष्य वदनं भगवान् शशाङ्को लज्जान्वितः स्वयमहो निलयं प्रविष्टः द्रष्टुं त्वदीयवदनं भगवान् दिनेशो जायाति देवि सदनं कुरु सुप्रभातम् पश्याम्ब केचित् धृतपूर्णकुम्भाः केचित् दयार्थे धृतपुष्पमालाः काचित् शुभाङ्गाननुवाद्यहस्ताः तिष्ठन्ति तेषां कुरु सुप्रभातम् भेरी मृदङ्गपणवानकवाद्यहस्ताः स्तोतुं महेशदयिते स्तुतिपाठकाः तिष्ठन्ति देवि समयं तव काङ्क्षमाणा उत्तिष्ठ दिव्यशयना कुरु सुप्रभातम् मातर्निरीक्ष्य वदनं भगवान् त्वदीयम् नैवोत्थितः शशिधिया शयितस्तवाङ्गे सम्बोधयाशु गिरिदेविमलं प्रभातम् जातं महेशदयिते कुरु सुप्रभातम् अन्तश्चरन्त्यास्तव भूषणानां झल् झल् ध्वनिं पुरकङ्कणानां श्रुत्वा प्रभाते तव दर्शनार्थी द्वारि स्थितोऽहं कुरु सुप्रभातम् वाणी पुस्तकमम्बिके गिरिसुते प्रधानि ब्रह्मा त्वं वरडम्बरं गिरिसुता गङ्गा च गङ्गाजलम् काळी ताळयुगं मृदङ्गयुगलं वृन्दा च नन्दा तथा नीला निर्मलदर्पणधृतवती तासां प्रभातं शुभम् उत्थाय देवि शयनात् भगवान् पुरारिः स्नातुं प्रयाति गिरिजे सुरलोकनस्याम् नैको हि गन्तुमनघे रमते दयार्द्रे उत्तिष्ठ देवि शयनात् कुरु सुप्रभातम् पश्याम केचित् फलपुष्पहस्ताः केचित् पुराणानि पठन्ति मातः पठन्ति वेदान् भगवत्तवाग्रे तेषां जनानां कुरु सुप्रभातम् लावण्यशेवधिमवेक्ष्य चिरं स्वदीयम् कन्दर्पदर्पदलनोऽपि वशङ्गतस्ते कामारिचुम्बितकपोलयुगं स्वदीयम् द्रष्टुस्थिताः वयमये कुरु सुप्रभातम् गाङ्गेयतोऽयमवगाह्य मुनीश्वरा स्वाम् गङ्गाजलैः स्नपयितुं बहवो धतांश्च धृत्वा शिरस्सु भवतीमभिकाङ्क्षमाणाः द्वारि स्थिता हि वरदे कुरु सुप्रभातम् मन्दारकुन्दकुसुमैरपि जातिपुष्पैः मालाकृताविरचितानि माल्यानि दिव्यपदयोरपि दातुमम्ब तिष्ठन्ति देवि मुनयः कुरु सुप्रभातम्
काञ्चीकलापपरिरम्भनितम्बबिम्बम् काश्मीरचन्दनविलेपितकण्ठदेशम् कामेशचुम्बितकपालमुदारनासा द्रष्टुस्थिताः वयमये कुरुतु प्रभातम् मन्दस्मितम् विमलचारुविशालनेत्रम् कण्ठस्थलम् कमलकोमलगर्भगौरम् चक्राङ्कितम् च युगलम् पदयोर्मृगाक्षी द्रष्टुस्थिताः वयमये कुरुतु प्रभातम् मन्दस्मितम् त्रिपुरनाशकरम् पुरारेः कामेश्वर प्रणयकोपहरम् स्मितम् तु मन्दस्मितम् विपुलहासमवेक्षितुम् ते मातस्थिताः वयमये कुरुतु प्रभातम् मातापितॄणाम् परिरक्षणार्थम् न चैव निद्रावशमेति लोके मातात्रयाणाम् जगतामपि त्वम् सदा विनिद्रा कुरुतु प्रभातम् मातर्मुरारिकमलासनवन्दिताङ्घ्याः नृत्यानि दिव्यमधुराणि मनोहराणि श्रोतुम् तवाम्बवचनानि शुभप्रदानि द्वारिस्थिताः वयमये कुरुतु प्रभातम् दिगम्बरो ब्रह्मकपालपाणिः विकीर्णकेशफणिवेष्टिताङ्गः तथापि मातस्तव देवि सङ्गात् महेश्वरो भूतु प्रभातम् अयि तु जननि दत्तस्तन्यपानेन देवी द्रविणशिशुरभूत्वैज्ञानसम्बन्धमूर्तिः द्रविणतनय भुक्त क्षीरशेषम् भवानी वितरसि यदि मातस्तु प्रभातम् भवेन्मे जननि तव कुमारस्तन्यपानप्रभावात् शिशुरपि तव भर्तुः भवानी प्रणवपदविशेषम् बोधयामास देवी यदि मयि च कृपातु सुप्रभातम् भवेन्मे विश्वनाथस्य विशालनेत्रा हालास्यनाथस्य नु नीलनेत्रा एकाम्रनाथस्य नु कामनेत्रा कामेशजाये कुरुतु प्रभातम् श्रीचन्द्रशेखर गुरुर्भगवान् शरण्ये श्रीचन्द्रशेखर गुरुर्भगवान् शरण्ये श्रीचन्द्रशेखर गुरुर्भगवान् शरण्ये त्वत्पादभक्तिभरितफलपुष्पपाणिः एकाम्रनाथ दयिते तव दर्शनार्थी तिष्ठत्ययं यतिनरो मम सुप्रभातम् एकाम्रनाथ दयिते ननु कामपीठे सम्पूजितासि वरदे गुरुशङ्करेण श्रीशङ्करादिगुरुवर्य समर्पिताङ्घ्रिम् द्रष्टुस्थिताः वयमये कुरुतु प्रभातम् दुरितशमनदक्षौ मृत्युसन्त्रासदक्षौ शरणमुपगतानाम् मुक्तिदौ ज्ञानदौतम् अभयवरदहस्तौ द्रष्टुमम्बस्थितो त्रिपुरदळनचाये सुप्रभातम् ममाये मातस्त्वदीयचरणम् हरिपद्मजाद्यैः वन्द्यम् रथाङ्गसरसीरुहशङ्खसिंहम् द्रष्टुम् च योगिजनमानसराजहंसम् द्वारिस्थितोऽस्मि वरदे कुरुतु प्रभातम् पश्यन्तु केचित् वदनम् त्वदीयम् शृण्वन्तु कल्याणगुणाम् तवान्ये नमन्तु पादाब्जयुगम् त्वदीयाः द्वारिस्थितानाम् कुरुतु प्रभातम् केचित् सुमेरोशिखरेति तुङ्गे केचित् मणिद्वीपवरे विशाले
पश्यन्तु केचित् स्वमृताभ्युमध्ये पश्याम्यहं त्वामिह सुप्रभातम् घोर्वामाङ्कसंस्था शशिनिभवदना नीलपद्मायताक्षी श्यामाङ्गा चारुहासा निबिडतरकुचा पक्वबिम्बाधरोत्री कामाक्षी कामदात्री कुटिलकचभरा भूषणे भूषिताङ्गी पश्यामः सुप्रभाते प्रणतजन्मता अद्य नः सुप्रभातम् कामप्रदा कल्पतरुर्विभासि नान्या गतिर्मेन नु चातकोऽहम् वर्षस्य भोगः कनकाम्बुधाराः काश्चित् सुधाराः मयि कल्पयसि त्रिलोचनप्रियां वन्दे वन्दे त्रिपुरसुन्दरी त्रिलोचनायिकां वन्दे सुप्रभातं ममाम्बिके कामाक्षि देव्यम्ब तवादृष्ट्या कृतं मयेदं खलु सुप्रभातम् सद्य फलं मे सुखमम्ब लब्ध्वम् तथा च मे दुःखदशाचताहि एवा प्रभाते पुरतस्तवान्ये पठन्ति भक्त्याननुसुप्रभातम् शृण्वन्ति ये वा त्वयि बद्धचित्ताः तेषां प्रभातं कुरु सुप्रभातम्।